स्वस्य वाजिनः सुरभिनो मुखाकरत्रणः योगं शीतारिषतु गावलेश्वराय महाविदे बहिस्नानं समर्पयामि ॐ शुक्रमसिज्योतिरसिदेयो वस्तवितो पुनः पचित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः गावलेश्वर स्वामिने नमः इति आद्य स्नानं समर्पयामि ॐ मधुमाता ऋतायते मधुक्षरन्ति सिन्धवः मधुस्नानं समर्पयामि ॐ स्वाधुर्भवस्मदिभ्यः जन्मने स्वाधुन्द्राय सहवेदनाम्ने स्वाधुत्राय वरुणाय वायवे बृहस्पतये मधुमाभ्यः दुर्गावलेश्वराय नमः शर्करेण स्नानं समर्पयामि अथ फलोदक स्नानम् अथ फलोदकेन स्नानम् फलोदकेन स्नानम् ओम या परिणीत्या फला पुष्पायाश्च विष्णुः बृहस्पति प्रसूदात् सानो मुञ्चन्द्वगुंहसः अथ फलोदकेन स्नानं समर्पयामि ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवोदयशवे नमः नमस्ते स्तुधन्वने बाहुभ्यां तदे नमः यातैः शिवतमा शिवं बभूवते धनुः शिवासरत्यागातपतया नोत्रमृणया याते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तनुवा सन्तमया गिरिशन्ताभिताकसैः यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां गुरुमाहि पुंसीः पुरुषं जगतो शिवेन वचसा त्वा गिरिशाश्चावधामसि प्रधानः सर्पमिज्जगतकष्मकुं सुमनासुतु अर्घ्यभोजदधिभक्तः प्रथमो दैव्याभिषेको महेपुष्य सर्पाञ्जम्भगं सर्पाश्रयातु धान्यः असो यस्ताम्रो वर्णमुत पप्रुष्युमङ्गलः एचे मागुं रुद्राभितो दिक्षुश्रिता सहस्रसो वैशाखं हेडैमहे असव्यो सर्पतिरीरग्रीवोऽहिरः तैनं गोपातृषण्णतृषण्णतहार्यः तैनं विश्वाभूतानि सदृष्ट्वा प्रणयादिरः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रपञ्चधन्वनस्त्वमुभयोरात्रियोज्यां याक्षते हस्तैषवपराता भगवो तद्यधनुष्वकं सहस्राक्षश्रेष्ठे विशेषिषल्याणां मुखादिवो नः सुमना भवः धनक्कवर्तिनो विसल्यो मानवाम्बुता हे धन्वस्येषवा पुरस्य निषङ्गतिः यादेः धर्मेढुष्टमहस्ते बभूपते धनुः आत्मान् विश्वतस्त्वमयक्मया परिभुजा नमस्ते अस्मायुधागाः तदागतिष्णवे उभाभ्यां ददे रमा बाहुभ्यां उपधन्वने हरिणे धन्वनो हेतिरस्मान् वरुणक्तु विस्वतः अथो यैषुधिस्तवारे अस्मिन्निदेहितम् शम्भवे नमः ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्येषाञ्च पदके नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदके नमो नमः तस्मिन् जनाय कृषे मदीनां पदके नमो नमो बभ्रुषाय विव्याधिनेन्द्राणां पदके नमो
रूपवेतिने पुष्ठानां पतके नमो नमो भवस्य हेत्यै जगतां पतके नमो नमो रुद्राय तथागाय नमो याम्याय दक्षेम्याय नमो उर्वर्याय कल्याय नमः आशुषेनाय चाशुरधाय नमः सूराय पविन्दते नमो वर्मिने च परोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दव्याय च नण्याय च नमो दुष्णवे च परमपुरुषाय च नमो दूताय च प्रहिताय च नमो दुष्णवे अतः निशिङ्गिने च निशमते च नमस्तीक्ष्णीशवे च युधने च नमस्वागताय च सुधन्वने च नमः सुत्याय च वत्याय च नमः काट्याय च दैत्याय च नमः सूर्याय च सरस्याय च नमो नाट्याय च वैसन्ताय च नमो कूप्याय च वट्याय च नमो वश्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमो इन्द्रियाय च वत्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च हरों हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सिंहाय च पदपतये च नमः बृहदाय च नसर्माय च विवरः स्तुहि श्रुतंगर्तसदं युवान वर्कन्न भीमभहत्वमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपवन्तु सेनाः परिणोरुद्रस्य हेतरप्रणुत्य परित्वेश्च धर्मदर्घायोः अवस्थिरामगमद्वस्तनुष्वमेभस्तोकाय तनयाय मृडय मेढिष्टमशिवतमशिवोऽस्मना भव परमे वृक्षागिरिं निधाय कृत्तिंसानाचरपिनाकं प्रदामिः निकिटितविलोहितमस्तेऽस्तु भगवः यास्ते सहस्रगुम् एतयोऽस्मन्निपवन्तुताः सहस्राणि सहस्रदा बाहुः तासामि जानो भगवत्प्राचीनामुखाकृतिः सहस्राणि सहस्रनिर्द्रादिभूम्याः तेषां सहस्रयोजने वधन्वानतन्वसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवानि नीलग्रीवाः शितिकण्ठाः सर्वाः क्षमाचराः नीलग्रीवाः शितिकण्ठा दिवं रुद्रावश्रिताः ये वृक्षेषु सुस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूताः अधिपतयो विशिखासक्कमग्निनः येनेषु विविध्यन्ति पात्रेषु विवदो जनानु ये पथां विदिरक्ष ऐलभृता युक्तिरः ये तीर्थानि प्रचरन्ति शुकान्तो निषङ्गिनः ये एतावन्तस्य भूयापुंस्य रुद्रावितस्थिरे एषाकं सहस्रयोजने वधन्वानतन्वसि नमो रुद्रेभ्यो ये पृथिव्याम्ये अन्तरिक्षे ये दिव्येषामन्नं वातो वृषमस्वस्तेभ्यो दशप्राचीर् दश दक्षिणा दश प्रतीचेतसोदीचेतसोऽध्वा नमस्तेभ्यो नमस्ते नो मृडयं तदेयं विष्णो यस्य नो त्वेष्टं भोजं वेद्धामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकन्वन्दनान् मृत्योरश्रीमानरादु योरत्रोत्म योत्रियोत्रियो विश्वाभवनादि गुरुस्मै रसायनोस्तु समुद्रहेतु सुधन्वा योत्पक्षेतहेतुस्य यत्वा आमहिषो मनसाय वृत्तं नमो अदृद्धे पवसरन्द्रवस्य आयं मे हस्तो हतराय मे भगवत्करः अयं मे विष्णवे एकयोगं चकाभिषणः एते सहस्रमयुतं पाशान् मृत्योमृत्या हन्तमे तान् यज्ञस्य मागया सर्वानवजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थरिषुद्धो माविशान्तकः तेनान्येनात्याजुष्वा नमोरुद्राय विष्णवे मृत्युर्मे पाहि इदमानस्य सर्वापरमृत्युर्नश्यतो आयुर्वर्धकां दीर्घामायुः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् श्री दुर्गामल्लेश्वरस्वामिने नमः इति पंचामृताभिषेकोऽस्तु साम्राजभट्टाभिषेकमस्तु सहना भवतु सहनो भवन्तु सह वीर्यं करवावहैः तेजस्विनावधीतमस्तु मा विद्विषावहैः ॐ शान्तिः शान्तिः शान्तिः।